हरिः ओम्। ॐ श्री परमात्मने नमः। श्रीमद्भगवद्गीता अतः द्वितीयोऽध्यायः सांख्ययोगः। अर्जुन उवाच स्वधर्मपि चावेक्ष्य न विकम्पितुमर्हसि धर्म्यार्थियुद्धक्षेयोन्न क्षत्रियस्य न विद्यते यदृच्छया चोपपन्नं स्वर्गद्वारमपामृतं सुखिनः क्षत्रियाः पार्थ लभन्ते युद्धमीदृशम् अतश्चेत्त्वमिमं धर्म्यं सङ्ग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययाम् सम्भावितस्य च कीर्तिः मरणादतिरिच्यते भयाद्रणादुपरतं मत्स्यन्ते त्वां महारथाः येषां च त्वां बहुमतः भूत्वा यास्यसि लाघवम् अवाच्यवादां च बहून् वदयिष्यन्ति तवाहिताः निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं नु किं हतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महिं तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि येषां ते विहिता सांख्ये बुद्धिर्योगेति मां शृणु बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि नेहाभिक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धिः एकेह कुरु नन्दन बहुशाखयनन्ता च बुद्धयो व्यवसायिनां यामिमां पुष्पितां वाचं प्रवदन्त्य विपच्चिताः वेदवादरतः पार्थ नान्यदस्तीति वादिनः कामात्मानः स्वर्गपराः जन्मकर्मफलप्रदां क्रियाविशेषबहुलां भोगैश्वर्यगतिं प्रति भोगैश्वर्यप्रसक्तानां तयापहृतचेतसां व्यवसायात्मिका बुद्धिः समादौ न विलीयते त्रैगुण्यविषया वेदाः निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थः निर्योगक्षेम आत्मवान् यावानार्थ उदपाने सर्वतः सम्प्लुतोदके तावान् स सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूः मा ते सङ्गोऽस्त्वकर्मणि योगस्थः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध्या सिद्ध्योः समे भूत्वा समात्वं योग उच्यते दूरेण ह्यवरां कर्म बुद्धयोगधनञ्जय बुद्धौ शरणमन्विच्छ कृपाणः फलहेतवः बुद्धियुक्तो जहातीह उभे सुकृतदुष्कृते तस्माद्योगाय युज्यस्व योगः कर्मसु कौशलं कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्ता हि पदं गच्छन्त्यनामयम् यदा ते मोहकलीलं बुद्धिर्व्यतितरिष्यति तदा गन्तासि निर्वेदं श्रोतव्यस्य श्रुतस्य च श्रुतिविप्रतिपन्ना ते यदा स्यास्तति निश्चला समादावचला बुद्धिः तदा योगमवाप्स्यसि। अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधृतस्य केशव स्थितदिक्किं प्रभाषेत किमासीत व्रजेत किम् श्रीभगवानुवाच प्रजाहाति यदा कामान् सर्वन् पार्थ मनोगतान् आत्मन्येवात्मानतुष्टः
स्थितप्रज्ञस्य दोच्यते दुःखेष्वनुद्विगमनाः सुखेषु विगतस्पृहाः वीतरागभयाक्रोधः स्थितधीर्मुनिरुच्यते यः सर्वत्राणभिस्नेहः तत्तत्रप्याशुभाशुभं नाभिनन्दन्ति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संहरते चायं कुर्मोऽङ्गानीव सर्वशः इन्द्रियाणीन्द्रियारेभ्य तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोपस्य परं दृष्टा निवर्तन्ते एततो हि कौन्तेय पुरुषस्य विपच्चितः इन्द्रियाणि प्रमादीनि हरन्ति प्रसभं मनः। हरिः ओम् श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ तृतीयोऽध्यायः साङ्ख्ययोगः अथो ज्ञानद्वयो तत्त्वं प्रज्ञावादा च भाषसे गतासुरगतासुश्च नानुसो सन्ति पण्डिताः न त्वेवाहञ्जानुनाशं तत्तत्तेने जनाधिपाः तथैव न भविष्यामः सर्वे मयमतः परं देहिनोऽस्मिन् यदादेहे कौवारं यौवनं यदा तथा देहं परप्राप्तिः धीरस्तस्य न मुच्यते मात्रा स्पष्टास्तु कौन्तेय श्रीतोषणसुखयुक्तदाः आगमापायिनो नित्याः तास्तिस्वस्वभारता यं हि न त्वजयन्ते ते पुरुषर्वा समदुःखसुखं वीरं त्वं वृतत्वाय कल्पते न ततो विद्यते भावः ताभावो विद्यते ततः उपयोतपि दुष्टोतः स्वरयोतस्वदर्शिभिः अविनाशित तद्विद्धि येन सर्वविदग्धरं विनाशमव्युत्यास्य न कच्चित् कर्तुमर्हसि अन्तवत्त इमे देहे नित्यशोक्यं शरीरिणः अनाशिनो प्रमेयस्य तस्मादुष्यस्व भारत एनं वेत्ति हन्तारं यच्चैनं मन्यते हतम् तौ न विजानीतः नायं हन्यते न जायते म्रियते वा कदाचित् न हन्यते परतं मत्स्यन्ते त्वां महारथाः यशं चेत्त्वं बहुमतः भूत्वा यास्यसि लाघवाम् अवाच्यवादां च बहु वदिष्यन्ति तवाहिताः निन्दन्तस्तव सामर्थ्यं ततो दुःखकरं नुपि हतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महीं तस्मादुत्तिष्ठ कौन्तेय उद्धाय कृतनिश्चयः सुखदुःखे समे कृत्वा लाभालाभौ जयाजयो ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि येषा ते विहिता साङ्ख्ये बुद्धिर्योगे त्रिमां शृणु बुद्ध्या युक्तो जहातीह कर्मबन्धं प्रवाप्स्यसि नेहाभिक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धिः एकैककुरु नन्दन बहुशाखहनन्ता च बुद्धिर्यो व्यवसायिनां यामिमां पुष्पितां वाचां प्रवदन्त विपच्चिताः वेदवादरताः नान्यदस्तीतिवादिनः कामात्मानं स्वर्गपराः जन्मकर्मफलप्रदां क्रियाविशेषबहुलां भोगैश्वर्यगतिं प्रति भोगैश्वर्यप्रसक्तानां तया प्रस्तुतचेतसां व्यवसायात्मिका बुद्धिः सामादौ न विधीयते त्रैगुण्यं विषया वेदः विद्वन्द्वो निष्त्रैगुण्यो भवार्जुन विद्वन्द्वो नित्वसस्वस्थः
निर्योगक्षेम आत्मवान् यावानार्थ उदपाने सर्वतः सम्प्लुतोदहे सर्वेषु वेदेषु ब्राह्मणस्य विजान्यतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भो मा ते सन्ध्योऽस्तु कर्मणि योगस्थः कुरु कर्माणि संगं त्यक्त्वा धनञ्जय सिद्ध्या सिद्ध्यो समे भूत्वा सामस्वानं योग उच्यते दूरेण ह्यवरं कर्म बुद्धियोग धनञ्जय बुद्धौ शरणमन्विष्य कृपाः फलमन्वेति। ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता अतः द्वितीयोऽध्यायः साङ्ख्ययोगः। संजय उवाच अशोच्यानन्वशोषत्वं प्रज्ञावादां च भाषसे गतां शून्यगतां शिक्षा नानुशोचन्ति पंडिताः न त्वेवाहं जातुनाशं न त्वं मेवे जनानि पाः न चैन भविष्यामः सर्वे वैतपरं देहिनोऽस्मिन् च दादेः कौराल्यं योदरं जना कथानेहं कथप्राप्तिं धीरस्तस्तनमुद्यते मात्रा तस्तास्तु कौन्तेय शीतोऽन्तसुखदुःखदाः आपमापायिनो नित्याः स्वाम् इति स्वस्थ भारत यं हीनविदयन्ते ते पुरुषं पुरुषड्वा समदुःखसुखं धीरं सोऽमृतत्वाय कल्पते नासतो विद्यते भावः नाभावो नित्यचेतसः उभयोरपि दुष्यन्तः त्वनयो तस्य तस्मिभिः अविनाशिकुतद्वि। श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ द्वितीयोऽध्यायः। अर्जुन उवाच स्वधर्मपि चावेक्षा न विकम्पितुमर्हसि धर्म्याद्धियुद्धाच्चेयोन्यच्छत्रियस्य न विद्यते यदृच्छया चोपपन्नं स्वर्गद्वारमपावृतं सुखिनः क्षत्रियाः पार्थ लभन्ते युद्धमीदृशम् अतः चेत्त्वमिमं धर्म्यं सङ्ग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापमाप्स्यसि अकीर्तिं चाभिभूतानि कथयिष्यन्ति ते व्ययम् सम्भावितस्य च कीर्तिः मरणादतिरिच्यते भयाद्रणादु परदं निस्सङ्ख्ये त्वमारभ येषां च त्वं बहुमतः भूतायासि लाघवम् अवाञ्च वादाञ्च बहून् निम्न वदयिष्यन्ति तवाहिता निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं नु किम् हतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महीम् तिष्ठ कौन्तेय जयः। ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता स्वधर्मपि चावेक्षा न विकम्पितुमर्हसि धर्म्याद्धियुद्धाच्चेयोन्यत् क्षत्रियस्य न विद्यते यदृच्छया चोपपन्नं तद्यद्वारमपावृतं सुखिनः क्षत्रियाः पार्थ लभन्ते युद्धमीदृशम् अतः चेत्त्वमिमं धर्म्यं सङ्ग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययम् सम्भावितस्य च कीर्तिः मरणादरिच्यते भयाद्रणादु परतं मंशन्ते त्वं महारथाः येषां च त्वं बहुमतः भूत्वा याससि लाघवम् वादाञ्च बहून् अवैष्यन्ति तवाहिताः निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं नु किम् हतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महीम् तस्मात् उत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः।